पुरुषोत्तम योग श्री भगवान ऊर्ध्वा ऊर्ध्वमूलमद शाखम् ऊर्ध्वमूलमदः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यतं वेद स वेदवित् अदशोर्ध्वप्रसूस्तादस्य शाखा गुणप्रबुधा विषयप्रबालम् अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धिनी मनुष्यलोके न रूपं शेतदुपलभ्यते नान्तो न चार्यश्च सम्प्रतिष्ठम् अश्वत्थमेनं सुविरूढमूलं शङ्खशस्त्रेण छित्त्वा तत्पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः पृष्ठता पुराणे निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृतकाम द्वन्द्वे विनिर्मुक्ता सुखदुःखसङ्गे गच्छन्ति मूढा पदव्यं ततः न तदभासयते सूर्यो न शशाङ्को न पावक यदगत्वा न निवर्तन्ते तद्धाम परमं मम ममेवासो जीवलोके जीवभूत सनातन मनसष्टान्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वर गृही त्वेतानि संयाति वायुगन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रान्तं स्थितं वापि भोजनं वा गुणान्वितं पश्यन्ति ज्ञानचक्षुषं यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतसः यदादित्यगतं तेजो जगद्भासयते अखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विधिमामकम् गामाविश्य च भूतानि धारयाम्यहमोजसाम् उष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मक अहं वैश्वानरो भूत्वा
प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचामन्यं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिज्ञानं पोहनं च वेदेश सर्वैरहमेव वेद्यो वेदान्तकुदेदविदेव चाहम् द्वाविमो पुरुषो लोकेऽक्षरश्चाक्षरीव च अक्षरः सर्वाणि भूतानि भूतत्वक्षरुच्यते उत्तमः पुरुषः त्वन्यः परमात्मदुदायत यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वर यस्माक्षरमतीतो अहमक्षरदापि चोतम् अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तम यो मामेव शम्भुरो जानाति पुरुषोत्तम स सर्वविद भजति मां सर्वभावेन भारत इति गुह्यत्वं शास्त्रमिदमुक्तं मया नद एतद्बुद्ध्वा बुद्धिमान् स्यात् कुतकुत्यस्य भारत। ॐ श्रीकृष्णायै नमः। नारायणायै नमोऽस्तु ते गोविन्दायै नमो नमः। ॐ विष्णवे नमः। नारायणाय नमोऽस्तु ते नारायण नमो नमः। ॐ विश्वं विष्णुवषट्कारो भूतभव्यभवत्प्रभु भूतभूतभूतभावुतात्मा भूतभावन भूतात्मा परमात्मा मुक्तानां परमां गतिः। न मंत्र न यंत्रो तदपि च न जानेतु तेर्महो न च आवाहनं ध्यानं तदपि च न जानेतु कथां न जाने मुद्राते तदपि च न जाने विलेपनम् परं जाने माता त्वदनुसरणं कले शरणं कले शरणं कले शरणं कले शरणं कले शरणं कले शरणम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते इति श्रीगणपति श्रीलक्ष्मीनारायण दत्तात्रेयं श्रीबालकृष्णवासुदेव शालिग्राम श्रीशिवलिंग पूजनम्। श्रीकृष्णार्पणमस्तु। ॐ